इदानीं गोपालानन्दस्वामिभिः अनुगृहीतायाः सुबोधिन्याः अनुसन्धानं कुर्मः। पूषन्नेकर्षे अत्र तु प्रार्थना विधीयते। यतो हि परमपुरुषस्य साक्षात्कारवेलायां तस्य दर्शनं न हि सुलभसाध्यं, महता हि दुःखेन क्लेशेन तदीयं तेजः तदीयेन केवलेन अनुग्रहेण एव आलोकयितुमेषः शक्नोति। यथा वा श्रीमद्भगवद्गीतायाम् अर्जुनाय परमपुरुषः श्रीकृष्णः विश्वरूपदर्शनमकारयत्, तदानीं दिव्यं तेजः यद्यपि प्रदत्तं तथापि सः द्रष्टुमशक्नुवानः आसीत्। नाहमिदम् अद्भुतं एतादृशं दर्शनं द्रष्टुं शक्नोमि, शीघ्रं स्वीयं प्राक्तनं स्वरूपं यत् अस्मत्कृते अनुगृहीतमासीत् तादृशमेव रूपं स्वीकृत्य समागच्छ इत्यपि प्रार्थनामकरोत्। यदा च साक्षात् सः परमपुरुषः दिव्यं तेजः प्रयच्छति, दिव्यं ददामि ते चक्षुः पश्य मेर्योगमैश्वरम्, तदानीमेव द्रष्टुं शक्नोमि इति वक्तुं शक्नोति। अन्यथा तु न। अतः भवद्दर्शन अयोग्यत्वेन रूपेण प्रतिबन्धकरूपेण विद्यमानान् तेजो रश्मीन् व्यपोह, अनुकूलञ्च समीहीकुरु समूहीकुरु इति प्रार्थनां करोति। दुष्प्रेक्ष तेजो रश्मीनां दूरीकरणं, योग्य तेजो रश्मीनां समूहीकरणार्थं प्रार्थना। साक्षात् परमपुरुषस्य अनुग्रहेणैव परमपुरुषस्य साक्षात्कारः शक्यः, अन्यथा न भवत्येव। योग्यं तेजः अनुगृह्णाति चेत् द्रष्टुं शक्नुमः। सद्यः प्रपञ्चदर्शनयोग्यत्वेन रूपेण अस्मत्कृते पाञ्चभौतिकं चक्षुः अन्वगृह्णत् स भगवान् पूर्णपुरुषोत्तमः। अतः एव खलु प्रपञ्चदर्शनं वा कर्तुं शक्नुमः। यदा च परमपुरुषस्य दर्शनस्य अपेक्षा भवति तदानीमपि परमपुरुषदर्शनयोग्य रश्मीनां समूहीकरणं, प्रतिबन्धकानां च रश्मीनां दूरीकरणं करोति चेदेव भवति। अतः परमपुरुषसाक्षात्कारप्रतिबन्धकरश्मीनां दूरीकरणार्थम् अनुकूलरश्मीनां समूहीकरणार्थञ्च एषा प्रार्थना। पूषन्नेकर्षे इत्यारभ्य अन्ते व्यूहरश्मीन् समूहतेजः यत्ते रूपं पश्यामि, तत्र पीठिकाम् आरचयन्ति आचार्याः गोपालानन्दस्वामिनः।
एवं परमात्म साक्षात्काराय मनसो नैर्मल्य प्रार्थनमकु प्रार्थनमुक्तम्। मनः निर्मलं भवति चेदेव परमात्म साक्षात्कारः शक्यः। तत्पूर्वम् अभिहितं पूर्णरूपेण सांगोपांगम उपपादितम् इत्यर्थः। मनः सर्वदा सर्वता निर्मलं भवेत् तदनुगृहाण इति तद्विषयिका प्रार्थना अभवत्। मनसो नैर्मल्य प्रार्थनमुक्तम् अथ निर्मलेपि मनसि। मनः निर्मलम्, चक्षुः अपि तादृशस्य परमपुरुषस्य दर्शनयोग्यं तु भवेत् खलु। प्रतिबन्धकतेजः वर्तते चेत् दर्शनं कर्तुं न शक्नोति। अतः निर्मलेऽपि मनसि तदीयदिव्यमङ्गलविग्रहतेजोराशेः दुष्प्रेक्षतया। मनोनिर्मलम् अनुसन्धानादिकं सततं करोति, प्रापञ्चिक विषयेभ्यः परिपूर्णरूपेण एषः परावृत्तः। शब्दस्पर्शरूपरसगन्धादिभ्यः लौकिकेभ्यः एतेभ्यः अतः मनः शुद्धम्। शुद्धेन मनसा परमपुरुषः ग्राह्यः। ग्राह्यस्य तस्य परमपुरुषस्य दिव्यमङ्गलविग्रहविशेषेण विशिष्टस्य चक्षुषा साक्षात्कारः दर्शनं भवेत् खलु। दिव्यमङ्गलविग्रहविशिष्टस्य तद्दिव्यमङ्गलविग्रहः अपि कीदृशः इति चेत् प्रकाशभूयिष्ठः, तेजो राशिभिः गुम्फितः। तेजो राशेः स्वप्रकाशभूयिष्ठस्य परमपुरुषस्य प्रेक्षणं प्रकर्षेण ईक्षणं दर्शनं साक्षात्कारः सहजतया न भवति। अतः वदति दुष्प्रेक्षतया। तदेकदर्शनलालसस्य परमात्मभक्तस्य मनः विशुद्धं सततं तदीयमेव अनुचिन्तनं चलति। दिव्यमङ्गलविग्रहविशिष्टवेषः इत्यादिकं तु शास्त्रैः अधिगतम्। अतः तादृशदिव्यमङ्गलविग्रहविशिष्टवेषेण परमपुरुषस्य दर्शन लालसा एतस्मिन् भक्ते तद्दर्शनं कर्तव्यमिति दिदृक्षा द्रष्टुमिच्छा। दिदृक्षया पूर्णरूपेण परितपति एषः। कथञ्चिदपि परमपुरुषस्य साक्षात्कारः भवेत्, दर्शनं भवेत्, दिव्यमङ्गलविग्रहविशिष्टस्य तस्य दर्शनं भवेत्, तेड्वा आवे तो जिना थाय, सः आगच्छेत् विग्रहविशिष्टवेषेण। आगत्य स्वीयं रूपं सः प्रदर्शयेत्, शीघ्रं प्रदर्शयेत् सः इत्येवं रूपेण एषः परितपति आर्तः भवति। तादृशस्य अस्य भक्तस्य
ದುಷ್ಪ್ರೇಕ್ಷ ಉಗ್ರತರ ತೇಜೋರಾಶೆ. ದುಷ್ಪ್ರೇಕ್ಷತ ಕಥಂ ದೀಪ್ತಿಮಾನ್ ಸಹ ಪರಮಪುರುಷ ತೇಜೋ ರಶ್ಮಿಭಿಃ ಗುಂಪಿತಃ ಸ್ವಪ್ರಕಾಶಃ. ರಶ್ಮಿಃ ತೇಜಃ ಯದಾ ಉಗ್ರಂ ಭವತಿ ತದಾನೀಮೇವ ದ್ರಷ್ಟುಂ ನ ಶಕ್ಯತೆ. ವಯಮಪಿ ಪಶ್ಯಾಮಃ ಖಲು ದೀಪಃ ಹ್ಯಾಲೋಜನ್ ಸದೃಶಃ ಕದಾಚಿತ್ ಭವತಿ ಚೇತ್ ದ್ರಷ್ಟುಂ ನ ಶಕ್ನುಮಃ. ಕದಾಚಿತ್ ವಿಡಿಯೋ ಕ್ಯಾಮರಾ ಕೃತೆ ಆಗಚ್ಛತಿ ಖಲು ಲೈಟ್, ತದ್ ದ್ರಷ್ಟುಂ ನ ಶಕ್ನುಮಃ. ಯತೋ ಹಿ ಉಗ್ರರಶ್ಮಯಃ ಯದಾ ಚ ತತ್ರ ಉಗ್ರತಾ ಅಪಗಚ್ಛತಿ ಸೌಮ್ಯತ ಸಮಾಯಾತಿ ತದಾನೀ ಕ್ಲೇಶೋ ನ ಭವತಿ. ಹಾ ಅಭಿ ಅಚ್ಛಾ ಹೈ ಚಲೋ ಐಸಾ ಬೋಲೇಂಗೆ. ಪರಮಪುರುಷಸ್ಯಾಪಿ ದರ್ಶನೆ ತತ್ರ ಉಗ್ರತಾ ಅಪಗಚ್ಛತ್, ಉಗ್ರತಾ ಅಪಗಚ್ಛತಿ ಚೇದೇವ ತಸ್ಯ ಪರಮಪುರುಷಸ್ಯ ಸ್ವಪ್ರಕಾಶ ಭೂಯಿಷ್ಟಸ್ಯ ದಿವ್ಯಮಯ ತೇಜೋಮಂಗಲ ವಿಗ್ರಹ ವಿಶಿಷ್ಟಸ್ಯ ತಸ್ಯ ದರ್ಶನಂ ಶಕ್ಯಂ ಅನ್ಯಥಾ ನ. ಅಥ ವರದಿ ಉಗ್ರತರ ತೇಜೋ ರಾಶೇ ಉಪಸಂಹರಣಂ ಭವೇತ್, ಸೌಮ್ಯ ತೇಜೋ ರಾಶೇ ಸಮೂಹೀಕರಣಂ ಭವೇತ್. ತದರ್ಥಂ ಪ್ರಾರ್ಥನಾ ವ್ಯೂಹ ರಶ್ಮೀನ್ ಸಮೂಹ ತೇಜ ಉಗ್ರ ರಶ್ಮೀನ್ ವ್ಯಪೋಹ ದಿವ್ಯ ಮಂಗಲ ವಿಗ್ರಹ ಸಾಕ್ಷಾತ್ಕಾರ ಅವಸರೆ ಪ್ರತಿಬಂಧಕಾನ್ ಉಗ್ರತರಾನ್ ರಶ್ಮೀನ್ ವ್ಯಪೋಹ ದೂರೀಕುರುಷ್ವ ಸೌಮ್ಯಾನ್ ಯೋಗ್ಯಾನ್ ಅನುಕೂಲಾನ್ ಸಾಕ್ಷಾತ್ಕಾರ ಅನುಕೂಲಾನ್ ತೇಜೋ ರಾಶೀನ್ ಸಮೂಹೀಕರು ಯೋಜಯ. ತತ್ರ ಉಗ್ರರಶ್ಮೇ ದೂರೀಕರಣ ಪ್ರಾರ್ಥನಾ ಏವ ಪ್ರಧಾನ. ತದ್ ದೂರೀಕರಣ ಅಭೂಚ್ಯತ್ ಪ್ರತಿಬಂಧಕ ನಿವೃತ್ತಿ ಭವತಿ ಚೇತ್ ಅನುಕೂಲಸ್ಯ ಸಂಪಾದನಂ ಭಗವತ್ ಕೃಪಯಾ ಕಥಮಪಿ ಭವತಿ. ಅತಃ ಉಗ್ರತರ ತೇಜೋ ರಾಶೇ ಸಮೂ ಉಪಸಂಹರಣಾರ್ಥಂ ದೂರೀಕರಣಾರ್ಥಂ ಪ್ರಾರ್ಥನಾ ಪ್ರಕಾರ ಉಚ್ಯತೆ ಅತ್ರ ಪೂಷನ್ನೇ ಕರ್ಷೇ ಇತ್ಯಾದಿನ. ಪೂಷನ್ ಏಕರ್ಷೇ ಯಮ ಸೂರ್ಯ ಪ್ರಾಜಾಪತ್ಯ ಏತೇ ಶಬ್ದಾಃ ಸರ್ವೇಪಿ ಸಂಬೋಧನ ಶಬ್ದಾಃ. ಯಮಸೂರ್ಯ ಪ್ರಜಾಪತ್ಯವ್ಯೂಹ ರಶ್ಮೀನ್ ಸಮೂಹ ತೇಜಃ ವ್ಯೂಹ ರಶ್ಮೀನ್ ಇತ್ಯಾರಭ್ಯ ಪ್ರಾರ್ಥನಾ. ಪೂಷನ್ ಸರ್ವಶರೀರತ್ವಾತ್ ಸರ್ವಶಬ್ದವಾಚ್ಯತ್ವೇನ ಪೂಷನ್ ಇತ್ಯುಕ್ತಿಃ. ಪೂಷನ್ ಪೋಷಣಸ್ವಭಾವ ಪೋಷಣ ಕಸ್ಯ ಕರೋತಿ ಆಶ್ರಿತಾನಾಂ ಪೋಷಣ ಕರೋತಿ. ಮಾತರಂ ಆಶ್ರಯತಿ ಶಿಶುಃ ಅತಃ ಮಾತಾ ಶಿಶೋಃ ಪೋಷಣ ಕರೋತಿ. ಸ್ವಾಮಿನಃ ಪರಮಪುರುಷಸ್ಯ ಆಶ್ರಯಂ ಅನ್ವಿಷನ್ ಶರಣಾಗತೋ ಭವತಿ ಭಕ್ತಃ ಅತಃ ಭಕ್ತಸ್ಯ ಪೋಷಣಂ ಕರೋತಿ ಸಹ ಪರಮಪುರುಷಃ ಪೂರ್ಣ ಪುರುಷೋತ್ತಮಃ.
ये आश्रयणं कुर्वन्ति यथा यथा आश्रयणं कुर्वन्ति यदा यदा च आश्रयणं कुर्वन्ति तेषां तेषां कृते तथा तदा तदा तथा तथा पोषणं करोति सः। लौकिकान् शब्दस्पर्शादीन् वाञ्छति चेत् तदनु गृह्णाति तद्वारा पोषणं करोति। अर्थकामपरायणानां कृते तदेव अनुगृह्णाति तद्वारा पोषणं करोति। मोक्षाभिलषुकाणां कृते स्वसाक्षात्काराभिलषुकाणां कृते तादृशं स्वामेव प्रदर्शयन् तान् पोषयति। अतः आश्रितानां पोषकः सः, अतः पोषन् पूषन् सूर्यः सूर्यरूपेण भूत्वा सः परमपुरुषः सर्वेषां पोषणं करोति। तत्र कुत्रापि उत्तमाधमभावः नीचोच्चभावो वा नास्ति। ये यथा आश्रयणं कुर्वन्ति तान् तथा पोषयति, अतः सः पूषन्। पोषणस्वभाव पुष्णाति इति पूषा। एवम् एवं सर्वेषामपि पोषणं करोति, नीचोच्चभावो नास्ति। सर्वेषां पोषणं कथं करोति? सर्वेषु पदार्थेषु परिपूर्णरूपेण प्रविश्य पोषणं करोति। न हि सूर्यः कदापि अस्मा वयं तत्र गच्छामः सूर्यलोकं तदानीमेव पोषणं करोति इति। सः स्वयम् उदयकालः भवति चेत् अलं, स्वतः बहिरागत्य स्वतः स्वतेजो रश्मिभिः प्रत्येकं पदार्थं परिपूर्णरूपेण यत्र क्वापि भवेत् तत् तत्र प्रविश्य तस्य पोषणं करोति। अतः सर्वेषामपि अन्तर्यामी सः भवति, अन्तः प्रविश्य पोषयति। सः तेजो रश्मिभिः प्रविश्य पोषयति। परमात्मा स्वयं समुत्पत्तिकाले प्रत्येकस्य पदार्थस्य अन्तः प्रवेशं विधाय तस्य पोषणं करोति। तत्र प्रविश्य पोषणं करोति, अतः प्रवेशानन्तरं एषः एव मुख्यः। अतः यं प्रविशति तत् तस्य शरीरं भवति, सर्वं प्रविशति अतः सर्वं शरीरं भवति। अतः परमपुरुषः सर्वशरीरः, यतोहि सः सर्वान्तर्यामी। सूर्यः पूषन् शब्देन उच्यमानः अपि सर्वशरीरः, यतोहि सर्वान् अपि प्रविश्य सः पोषयति। अतः स्पष्टरूपेण व्याख्यानं कुर्वन्ति गोपालानन्दस्वामिनः, सर्वशरीरत्वात् पूषन् इति। सर्वं शरीरं भवति, सर्वस्य प्रविशति, सर्वस्यापि सर्वं प्रविशति, सर्वस्यापि अन्तर्यामी भवति। अतः सर्वैः अपि शब्दैः वाच्यः अपि सः परमपुरुषः एव। पुरतः विद्यमानम् एकं घटतत्वं पटतत्वं पुस्तकतत्वं किमपि वा भवेत्, तत्सर्वमपि प्रविश्य तस्य नाम्नः कारणं रूपस्यापि कारणं सः परमपुरुषः एव भवति खलु। अतः सर्वशरीरः सः,
तत्तत् शब्दैः तत् पुस्तकं न वाच्यं तः सः घटः न वाच्यः सः पटः न केवलं वाच्यः तदन्तर्यामी परमपुरुषः एव वाच्यः अतः सर्वशब्दवाच्यत्वमपि तस्य अतः पूषन् इत्येवं रूपेण प्रयोगः ये कर्षे एक ऋषिः एकः ऋषिः एक ऋषिः एकश्चासौ ऋषिश्च संबोधनविभक्तौ एक ऋषे इति हे एक ऋषे ऋषिः क्रांतदर्शि ज्ञायते तस्य दर्शने क्रांतिः वर्तते ऋषेः दर्शने क्रांतिर्वर्तते का क्रांतिः सामान्यजनाः यदवलोकयन्ति तदपेक्षयापि उत्कृष्टं किमपि येभिः द्रष्टुम् अयोग्यं किञ्चित् सः द्रष्टुं शक्नोति तादृशी क्रांतिः है ना ऋषीणां दर्शने हलो ऋषीणां दर्शने क्रांतिर्भवति वयं तु केवलं इन्द्रियेण यत् द्रष्टुं योग्यं यद्वर्तते तदेव दर्शनं कर्तुं शक्नुमः ऋषयः अतीन्द्रियमपि द्रष्टुं शक्नुवन्ति सा एव क्रान्तिः तेषां दर्शने अतः ते क्रान्तदर्शिनः ऋषिः अतीन्द्रियदर्शी एक ऋषिः अद्वितीय अतीन्द्रियदर्शी ऋषीणां मध्येऽपि एषः अद्वितीयः ऋषयः बहवः खलु ऋषयः अपि द्रष्टुं न शक्नुवन्ति तादृशमपि एषः द्रष्टुं शक्नोति द्वितीयः अपरः ऋषिः अपि एतादृशः कश्चन न उपलभ्यते अतः अद्वितीयक्रान्तदर्शी अतीन्द्रियार्थदर्शी परमपुरुषः कथम् अद्वितीयत्वम् यदा चिन्तयति ऋषिः तदानीं स्वीयेन योगमहिम्ना द्रष्टुं शक्नोति वसिष्ठः ऋषिः विश्वामित्रः ऋषिः भृगुः महर्षिः जैमिनिः महर्षिः एते सर्वेपि क्रान्तदर्शिनः यदा च ते ध्यानासक्ताः भवन्ति योगपट्टं धारयन्ति तदानीं स्वीयेन योगमहिम्ना कमपि द्रष्टुं शक्नुवन्ति पुरतः विद्यमानस्य कस्यापि पुरुषस्य भूतभविष्यद्वर्तमानादिकं निखिलमपि लीलाजालं सप्रेमं पूर्णरूपेण कात्स्न्येन उपपादयितुं शक्नुवन्ति परन्तु परमपुरुषः एव नास्ति न केवलम् एतावदेव एषः परमपुरुषः एकर्षिः सर्वं सर्वतः सर्वदा स्वयं साक्षात् कुर्वन् कर्तुं क्षमः एते यदा ध्यानम् आसक्ताः भवन्ति ध्यानासक्ताः भवन्ति योगमार्गं प्रविशन्ति तदानीं द्रष्टुं शक्नुवन्ति सः परमपुरुषः नित्ययोगी सर्वं द्रष्टुं शक्नोति सर्वदा द्रष्टुं शक्नोति सर्वप्रकारेण सर्वतः अपि द्रष्टुं शक्नोति
स्वयं अन्यस्य कस्यापि अपेक्षा नास्ति, योग महिमायाः अपि अपेक्षा नास्ति, स्वयं योग महिमां अन्येभ्यः वितरति खलु। अतः स्वयं अन्य अपेक्षया तेषां कृते योग महिमायाः अपेक्षा वर्तते, ऋषीणां कृते एतस्य कृते तदपेक्षापि नास्ति। अतः स्वयं साक्षात्कर्तुं क्षमः, अतः अद्वितीयक्रान्तदर्शी। एतत् समः अन्यः अतीन्द्रिय अर्थदर्शनकुशलः नास्त्येव, एषः एकाकी तादृशः। अतः एकर्षे यम सूर्य यम यमयतीति यमः यमयति नियमयति इत्यर्थः, नियमयतीति यमः। सर्वस्यापि नियमनं एषः करोति, कथम्? अन्तःप्रविश्य अन्तःप्रविष्टशास्ताजनानां सर्वात्मा इत्युपनिषत्। अतः हे यम नियमनकुशला, सर्वम् अन्तःप्रविश्य नियमयसि, अतः त्वं यमः। अतः त्वां यम इति सम्बोधनं कुर्वन् अस्मि। हे यम सूर्य सृष्ट्याश्रितानां धियं ईरयति यः सः सूर्यः। ईरयति इति यः, सशब्दः सृष्टिं वक्ति, सुष्ठु ये परमपुरुषम् आश्रयन्ति, सुष्ठु ये परमपुरुषम् आश्रयन्ति, परमपुरुषशरणागताः ये भवन्ति तेषां कृते बुद्धिं प्रयच्छति। बुद्धिं प्रयच्छति, धियो यो नः प्रचोदयात्, गायत्रीमन्त्रः, सूर्योपासनमन्त्रः। यः नः धियः प्रचोदयात्, नः अस्माकं धियः बुद्धिः, तत् प्रचोदयात् प्रेरयेत् सः। वरेण्यं भर्गः परमपुरुषः, तस्य वरणं कुर्मः चेत्, तत् प्रार्थनां कुर्मः, तदाश्रिताः यदा भवामः, तदानीं सः बुद्ध्या अस्मान् प्रेरयति। ददामि बुद्धियोगं तं येन माम् उपयान्ति ते, ये मदाश्रिताः भवन्ति तेषां कृते अहं बुद्धियोगं प्रयच्छामि, यादृशेन बुद्धियोगेन ते मां परिपूर्णरूपेण आश्रयितुं शक्नुयुः इत्यर्थः। ये शरणागताः तेषां कृते सुष्ठु बुद्धिं बुद्धिप्रेरणा उत्तमा अभवत् चेदलम् अस्माभिः ज्ञेयम् ओ भगवतः कृपा वर्तते इति।
यदा बुद्धिः च्युता भवति धीः च्युता भवति तदानीमेव एषः पुरुषः पतनमार्गम् अधितिष्ठति. बुद्धिः सुरुचिरा वर्तते चेत् अस्माभिः निश्चेतव्यं किं भगवत्कृपा ईषदिव अस्मदुपरि वर्तते. येषु परमपुरुषः कृपाविलासं प्रदर्शयति तत्र सर्वप्रथमं योग्यं बुद्धियोगं प्रयच्छति. अतः सूर्यः आश्रितानां बुद्धियोगप्रदाता, भगवच्चरणागतानां सूर्यमण्डलमध्यस्थस्य तस्य परमपुरुषस्य नारायणस्य उपासकानां कृते सुष्ठु बुद्धियोगं प्रयच्छति. धियं ईरयति प्रेरयति सः सूर्यः. तस्य सम्बुद्धिः नाम सम्बोधनं सूर्य, हे सूर्य ददामि बुद्धियोगं तम् इति गीतायां स्मरणात्. पूषन् एकर्षे यम सूर्य. अग्रे पुनः अपरः सम्बोधनशब्दः प्राजापत्य इति. प्राजापत्य प्रजानां पतिः, प्रजापतिः प्रजापतेः अपत्यम् अथवा प्रजापतेः अयं प्राजापत्यः. प्राजापत्य इति सम्बोधनम्. यदि प्रजानां पतिः इत्येव भवति स्वार्थेष्यञ्जिप्रत्ययः तदानीं प्राजापत्य इति चेत् प्रजापते इत्यर्थः. अतः वदति तद्धिते षञ्प्रत्ययः अत्र भवति स्वार्थेष्यञ्. पूर्वं वेदान्तदेशिकभाष्ये उक्तमासीत् खलु यत् अनपेक्षितप्रत्ययार्थो वा इति, अविवक्षितप्रत्ययार्थो वा इति. प्रत्ययार्थः यदि न विवक्ष्यते तदानीं प्राजापत्य इत्यस्य प्रजापतिः इत्यस्य यो अर्थः स एव अर्थः. तत्र सम्बुद्धिः अस्त्येव सम्बोधनम्. अतः प्राजापत्या इति चेत् हे प्रजापते इत्यर्थः, हे प्रजानां पते इत्यर्थः. पतिं विश्वस्यात्मेश्वरम् इति तैत्तिरीयनारायण उपनिषत्. विश्वस्य पतिम् आत्मेश्वरम्, आत्मनां जीवानाञ्च सर्वेषाम् ईश्वरः अयं विश्वस्य पतिः. चिदचिदात्मकस्य अस्य प्रपञ्चस्य पतिः तादृशं तम् इति नारायण उपनिषदि उक्तत्वात् तमेव अर्थम् अत्र मनसि निधाय सम्बोधनं. हे प्रजापते, हे प्राजापत्य इति. एवं बहुधा परमात्मानं सम्बोध्य पूषन्नित्यारभ्य प्राजापत्य एतावत्पर्यन्तं सम्बोधनं विधाय प्रार्थनां करोति व्यूहरश्मीन् इति. रश्मीन् व्यूह, तेजो रश्मीन्, रश्मयः ये परं प्रतिबन्धकाः वर्तन्ते तान् उपसंहर इत्यर्थः. रश्मीन् भवदीय दिव्यदेहरश्मीन्, भवतां दिव्यमङ्गलविग्रहः
देहः दिव्यदेहः दिव्यत्वादेव हेतोः प्रकाशभूयिष्ठता परिपूर्णरूपेण स्वप्रकाशस्वरूपः प्रकृष्टप्रकाशः अतः दिव्यदेहे ये रश्मयः वर्तन्ते भवद्दर्शनप्रतिबन्धकरूपेण वर्तन्ते प्रकाशाधिक्यात् द्रष्टुमशक्यम् इत्येवं रूपेण यद्वर्तते तत्सर्वमपि क्षणमात्रमुपसंहर किञ्चित्कालमुपसंहर येन भवद्दर्शनं दिव्यमङ्गलविग्रहस्य मत्कृते परिपूर्णरूपेण भवेदित्यर्थः परमात्मा परमपुरुषः पूर्णपुरुषोत्तमः दिव्यैः आभूषणैः परिपूर्णरूपेण अलङ्कृतः भवति किरीटमुकुटचूडावतंसमकरकुण्डलग्रैवेयकहारकेयूरकटकश्रीवत्सकौस्तुभमुक्तादामोदर उदरबन्धनादिभिः विविधैः दिव्यैः आभरणैः परमपुरुषः परिपूर्णरूपेण दिव्ये मङ्गले मण्टपे समाभूषितः भवति तदानीं दर्शनं तदीयं न हि पूर्णरूपेण भवितुमर्हति यदा च परमपुरुषस्य भगवतः दिव्यमङ्गलविग्रहविशिष्टस्य अभिषेककालः समायाति तदानीं तान् आभूषणादीन् निखिलान् अपि अवतारयन्ति अर्चकाः तदा च दिव्यमङ्गलविग्रहस्य शोभा परिपूर्णरूपेण दर्शनयोग्यः भवति तदानीं निराभरणसुन्दरः भवति भगवान् यदा च एवं क्षणमात्रं तत्सर्वस्य दिव्य आभरणादीनाञ्च उपसंहारः भवति तदानीमेव दर्शनं शक्यम् एवं परमपुरुषस्य दिव्यतेजः तेजो राशिभिः सह भूयिष्ठः अतः दर्शनयोग्यः न भवति यदा च तेजो राशयः परिपूर्णरूपेण उपसंहृताः भवन्ति तदानीं तदीयं दर्शनं शक्यम् इत्यर्थः अतः भक्ति भवदीय दिव्य तेजो देह रश्मीन् व्यूह क्षणमात्रमुपसंहर वयम् असमर्थः तद्दर्शने इति भावः यत् तेजः अस्मन्नयन सुखावहं तत्समूह तत् पुञ्जीकुरु यत्तेजः दिव्यतेजो रश्मिन् ओ क्षणम् दर्शनयोग्यत्वेन रूपेण विद्यमानान् प्रकाशान् अस्माकं नयनेन द्रष्टुं योग्यरूपेण विद्यमानान् पुञ्जीकुरु यत्ते रूपं कल्याणतमं तत्ते पश्यामि येन पुञ्जीकृतेन अनेन अनुकूलेन तेजो रश्मिना भवतां दिव्यमङ्गलविग्रहगतानां कल्याणानाञ्च गुणानां रूपाणाञ्च सर्वेषां दर्शनं भवेत् यत् कल्याणतमं ते रूपं सकलमङ्गलावहं कल्याणतमम् इति चेत् कल्याणं मङ्गलं शुभं कल्याण आवहं मङ्गलावहं निखिलमपि ते रूपं पश्यामि परमपुरुषस्य दर्शनेन परमपुरुषगतदिव्यमङ्गलानाञ्च गुणानाञ्च साक्षात्कारेण द्रष्टुः मङ्गलं भवति खलु शुभं भवति
अतः वदति तत् ते पश्यामि, ते पश्येयम् इत्यर्थे पश्यामि इत्यर्थः, पश्येयम् इत्यर्थः, पश्यामि इति प्रयोगः छान्दसप्रयोगः, पश्यामि इत्यर्थे पश्येयम् इत्यर्थे पश्यामि इति प्रयोगः इत्यर्थः। तत्कथं निरूपयति अग्रे, कोटिसूर्यप्रकाशवत् अत्युग्रं तेजः उपसंहृत्य मादृशजनदर्शनक्षमं सौम्यं तेजः स्वीकृत्य दिव्य अमृत दिव्य अमृतम् अत्याह्लादकं दिव्यरूपं मम लोचनसात्कुरु इति भावः। प्रायः स्पष्टं, कोटिसूर्यप्रकाशः सः इदानीं भुवितले परिदृश्यमानः सूर्यः, प्रातःसूर्यः, तत्रापि मध्याह्नसूर्यः, तस्य सूर्यस्य कोटिप्रकाशः, कोटिगुणितः प्रकाशः, तर्हि द्रष्टुं शक्यते वा? 100 वाट्स् बल्ब् द्रष्टुं शक्नुमः, 1000 वाट्स् कदाचित् किञ्चिदिव, 10,000,000 वाट्स् भवति चेत् तादृशस्य दीपस्य दर्शनं न हि शक्यं भवति खलु। तादृशम् उग्रं तेजः, अत्युग्रं तेजः, तत् उपसंहर, सौम्यं योजय, यथा सूर्यस्य उदयकालीनः प्रकाशः आहोस्वित् अस्तमयकालीनः प्रकाशः अतिसौम्यः दर्शनयोग्यः साक्षात्कारार्हः उपासनार्हः, तादृशं दर्शनक्षमं सौम्यं तेजः स्वीकृत्य दिव्यामृत आह्लादकं दिव्यं रूपं, तद्रूपम् आह्लादजनकं, सायं सूर्यस्य उदयमानस्य च सूर्यस्य दर्शनार्थं खलु कातराः भवन्ति जनाः, यतोहि सौम्यं तेजः। सन्सेट् पायिण्ट् यत्र उदेति तत्रापि सूर्यस्य दर्शनार्थं कातराः भवन्ति, तदर्थं तदानीमेव अर्घ्यप्रदानादिकं यच्छन्ति, तदानीमेव गायत्रीमन्त्रपुरश्चरणपुरःसरं सूर्यनारायणस्य उपासनञ्च कुर्वन्ति, प्रत्यक्षदेवतस्य तस्य देवस्य तस्य। मम लोचनसात्कुरु, तर्हि पञ्चभौतिकमिदं देहः, पञ्चभौतिकोऽयं देहः, पञ्चभौतिकञ्च इदं लोचनं चक्षुः, तत्र साक्षात्कारः यथा भवेत् तथा करोतु। ईदृशो दिव्यतेजसि प्रणष्टदृष्टयः कतिचन भगवत्प्रसादविमुखाः अविग्रहं भगवन्तम् आहुः। दिव्यतेजसि प्रणष्टदृष्टयः कतिचन, दिव्यतेजो दर्शनेन अत्युग्रतेजो दर्शनेन दृष्टिः एव प्रणष्टा, लोचनमेव प्रणष्टम्। येषाञ्च लोचनं प्रणष्टं ते खलु भगवति भवति दिव्यमङ्गलविग्रहस्य आकारस्य अभावम् उपपादयन्ति। यदा च दृष्टिः प्रणष्टा तदानीं प्रसादेन विमुखः खलु, अतः तादृशाः एव भगवन्तं भवन्तम् अविग्रहम् आहुः, विग्रहरहितम् आहुः। श्रुतिस्तु दिव्यमङ्गलविग्रहविशिष्टवेषमेव त्वाम् उपपादयति,
श्रुतिस्तु जागर्ति या भगवतः परब्रह्मणो दिव्य रूपं बोधयति। श्रुति की स्पष्ट रूपेण उपपादयति परम पुरुषस्य अस्य दिव्य मंगल विग्रह वैशिष्ट्यम उपपादयति। हिरण्मय हिरण्मयः पुरुषः य एषोऽन्तरादित्ये हिरण्मयः पुरुषः पुरुषो दृश्यते हिरण्यरश्मिः। हिरण्यरश्मिः हिरण्यकेशाः आप्रणखात् सर्व एव सुवर्णः। छान्दोग्योपनिषत्। हिरण्यश्मश्रुः हिरण्यकेशः यः अन्तरादित्ये हिरण्मयः पुरुषः आदित्यस्य अन्तः स्पष्टरूपेण उपपादनं सः पुरुषः हिरण्मयः पुरुषः सवितृमण्डलमध्यवर्ति नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुः हिरण्मयपुरुषः तादृशः सः दृश्यते। आप्रणखात् सर्व एव सुवर्णः केशाः अपि सुवर्णवर्णाः श्मश्रुः अपि सुवर्णवर्णः नाम स्वर्णः एव आप्रणखात् परिपूर्णरूपेण स्वर्णविग्रहः अयं परमपुरुषः इति स्पष्टरूपेण श्रुतिः भगवतः परब्रह्मणः दिव्यं रूपं बोधयति। तत्र अन्वयः रुक्माभं स्वप्नधिगम्यम् आभः आभः इति चेत् प्रकाशः आसमन्तात् भाति इति आभः परिपूर्णरूपेण प्रकाशयति सः प्रकाशः। कीदृशः प्रकाशः? रुक्मप्रकाशः रुक्म आभः रुक्मन्नाम सुवर्णम् रुक्माभः स्वर्णप्रकाशः सः धिया बुद्ध्या गम्यः ज्ञेयः स्वप्नधिगम्यः इत्यर्थः। यथा स्वप्ने वयं साक्षात्कारं कुर्मः तथा अस्य परमपुरुषस्य साक्षात्कारः स्वप्नतुल्यो हि तस्य साक्षात्कारः इत्यर्थः। स्वप्नसदृशः एव तस्य साक्षात्कारः। यथा स्वप्ने वयं विशिष्टवेषेण दर्शनादिकं कुर्मः तथा परमपुरुषस्य साक्षात्कारः। कदाचित् वयमपि उपवर्णयामः खलु इदं सर्वं स्वप्नसदृशम् अभवत् इति, नाम स्वप्ने यथा भानं परिपूर्णरूपेण स्पष्टरूपेण कदाचित् भौतिकरूपेण भवितुं नार्हतीव आभाति तदपि स्वप्ने वयम् अनुभोक्तुं शक्नुमः। सः स्वप्नधीः यथा भवति तथा परमपुरुषः गम्यः साक्षात्कार्यः सः कः? रुक्माभः स्वर्णवर्णः। निराकारः चेत् स्वर्णवर्णः इति वक्तुं शक्यते वा? विग्रहरहितः चेत् स्वर्णवर्णः इति वक्तुं शक्यते वा? सर्वकर्म सर्वगन्धः सर्वरसः परमपुरुषः जगतीतले ये ये गन्धाः वर्तन्ते सुगन्धाः तैः सर्वैः अपि गन्धैः समाविष्टः सर्वैः अपि कर्मभिः आराध्यः सर्वैः रसैः अपि सः परिपोष्यः तोष्यः विशिष्टः रसानां कर्मणां गन्धानाञ्च सर्वेषाञ्च उदयः उत्पत्तिः तस्मात् परमपुरुषात् विश्वरूपात् एव समुद्भवन्ति। अतः सर्वकर्मा सर्वगन्तः सर्वरसः
निखिलान्यपि नित्य नैमित्तिकादीनि निखिलानि कर्माणि अपि तस्मादेव समुखलु समुत्पन्नानि तस्मिन्नेव आलोक्यन्ते यदा पश्य पश्यते रुक्मवर्णम् यदा च एषः पश्यः द्रष्टुं योग्यः भूत्वा अयं जीवः रुक्मवर्णं पश्यते तदा एव एषः मुक्तो भवति रुक्मवर्णं स्वर्णवर्णस्य तस्य साक्षात्कारः परिपूर्णदिव्यमङ्गलविग्रहविशिष्टस्य तस्य साक्षात्कारः यदा भवति तदानीमेव एतस्य कृते मोक्षः तदानीमेव एषः निर्मुक्तः भवति मुक्तः भवति इति स्पष्टरूपेण परमपुरुषस्य विग्रहवैशिष्ट्यस्य उपपादनात् भगवत्प्रसादविमुखाः केचन अविग्रहं भगवन्तम् आहुः तन्निराकरोति अत्र इत्यर्थः तन्निराकृत्य उपपादयति इत्यर्थः व्यूहतेजः व्यूहरश्मीन् समूहतेजः इति योऽसौ पुरुषः अहं सोऽहमस्मि योऽसावसौ पुरुषः सोऽहमस्मि सकलजगद्व्यापकत्वेन यः पुरुषः उक्तः यः असौ पुरुषः यः असौ असौ पुरुषः इदमः प्रत्यक्षगतं समीपतरवर्ति च एतदो रूपम् अदसस्तु विप्रकृष्टे तदिति परोक्षे विजानीय अदशब्देन प्रयोगः यः असौ पुरुषः असौ कः सर्वत्र व्यापकत्वेन रूपेण यः पुरुषः उक्तः सः अहमस्मि एतेन स्वातन्त्र्यभ्रमनिवृत्तिरुक्ता सर्वव्यापकत्वेन यो अस्ति स एव अहं नाम मय्यपि स एव व्यापकः मय्यपि स एव व्यापकः मयि या या प्रवृत्तिः भवति ताः अपि सर्वाः अपि प्रवृत्तयः मयि विद्यमानेन तेन भगवता एव कार्यते अहं स्वतन्त्रः नास्मि अहं न कुत्रापि कदापि कथमपि प्रवृत्तो भवितुमर्हामि सः मां प्रवर्तयति अतः स्वतन्त्रः अहम् इत्याकारिका या यः भ्रमः वर्तते सः भ्रमः अनेन निवृत्तो भवति यः असौ पुरुषः इति कथने यः असौ पुरुषः सः एव अहम् इत्याकारक अर्थ अनुसन्धानेन एवं त्वत्पारतन्त्र्य अनुसन्धानयुक्ताय मह्यं कल्याणतमं रूपं दर्शय इति भावः एवञ्च त्वत्पारतन्त्र्यं वर्तते यः असौ सः अस्मि अतः अहं स्वतन्त्रः नास्मि अहं यदि स्वतन्त्ररूपेण भवद्दर्शनार्थं प्रवृत्तो भवामि तदानीं भवद्दर्शनमपि न हि शक्यम् यदा च भवदनुग्रहविशेषः भवितुमर्हति तदानीमेव अहं भवन्तं भगवन्तं साक्षात्कर्तुं शक्नुयाम् अतः त्वत्पारतन्त्र्य अनुसन्धानयुक्ताय मह्यं कल्याणतमं रूपं त्वदीयं कल्याणतमं रूपं दर्शय यद्वा योऽसौ पुरुषः यः असौ पुरुषः अपहतपात्मा विजरो विमृत्युर्विशोको विजिगत्सो अपिपासो सत्यकामः सत्यसङ्कल्पः इत्यादिरूपेण छान्दोग्योपनिषदि उपपादितः यतादृशः यः असौ पुरुषः सः अस्मि
इति स्वभाविक स्वाभाविक रूपेण श्रूयमानः पुरुषः प्रत्यगात्मा सः अहमस्मि। यः असौ छान्दोग्योपनिषदादिषु उपपादितः जीवात्मनः स्वरूप विशेष विशिष्टत्वेन रूपेण सः अहमस्मि। एतेन देवाद्याकारभ्रमनिवर्तिपूर्वक परिशुद्धात्मस्वरूपानुसन्धानमुक्तम्। एतेन अहं परिशुद्धः अस्मि। देवतिर्यं मनुष्यस्थावरादयः ये परम् आकाराः वर्तन्ते ते सर्वेपि आकाराः प्रकृतिसम्बन्धेन समागताः। ते सर्वेपि आकाराः मदीयाः इत्याकारकः भ्रमः एव। तादृशभ्रमनिवृत्तिपूर्वकपरिशुद्ध आत्मानुसन्धानं भवति। तदेवं प्रकृतिविविक्त आत्मज्ञानवते मह्यं पात्रभूताय दिव्यरूपं दर्शय इति भावः। प्रकृतिविविक्त आत्मस्वरूपं प्रकृतिसम्बन्धः यावता भवति तावता एव खलु अहं देवः, अहं मनुष्यः, अहं ब्राह्मणः, अहं वैश्यः, अहं साधुः, अहं परिव्राजकः इत्यादयः भावाः। प्रकृतिवियुक्त आत्मज्ञानं भवति चेत् शुद्धात्मस्वरूपं भवति। तदानीम् अहं प्रकृतिवियुक्त आत्मस्वरूपवान् अपहतपात्मत्वादिगुणतः तदानीं योग्यः, साक्षात्कारयोग्यः। अतः साक्षात्कारयोग्यश्चेत् पात्रभूतः, पात्रभूताय मह्यं दिव्यं रूपं दर्शय। व्यूहरश्मीन् समूहतेजः यत्ते रूपं कल्याणतमं तत्ते पश्यामि। अस्तु। योऽसावसौ पुरुषः सोऽहमस्मि। जय श्री स्वामी।